जनोऽयं सन्तप्तो जननि भवचण्डां सुकिरणैः अलब्धवैकं सीतं कणमपि परज्ञानपयसः तमोमार्गे पान्दस्थव घटति कामाक्षी शिशिरां पदाम्भोजच्छायां परमशिवजाये मृगयते जयत्यम्बा श्रीमन्नखकिरणचीनां सुखमयं वितानं बिभ्राणे सुरमुकुटसङ्घट्टमशृणे निजारुण्यक्षौमस्तरणवती कामाक्षी सुलभा बुधैः संविन्नारी तव चरणमाणिक्य भवने प्रीमहाकामाक्षी स्फुरितरुणादिच्चिरणश्रियो मूलद्रव्यं तव चरणमन्द्रीन्द्रतनये सुरेन्द्र समापूरयति यतसौ त्वान्तमखिलं ध्वनिते धिग्भागनपि च महसा पाटलयते महाभाष्यव्याख्यापटुसेनमारोपयति वा स्मरव्यापारेषापि सुननिटिलं कारयति वा द्विरेफाणा मज्जसयति सततं बाधि वसतिं प्रणम्रान् कामाक्षापदनलिनमहात्म्यगरिमा विवेकाम्ब श्रोत्नः स्वप्नपरिपाटी सिसिरिते समीभूते सस्त्रस्मरणहलसम्कर्ष नवसात् सतां चेतः क्षेत्रे वपति तव कामाक्षी चरणो महासंवित्सस्य प्रकरवरबीजं गिरिसुते दधानो मन्दारस्तबकपरिपाटीं न खरु च वहं दीप्तां सोणाङ्गुलिपटलचाम्पेयकलिकाम् अशोकोल्लासं नः प्रचरयत् कामाक्षी चरणो विकासी वा सन्तः समय इव ते सर्वदयिते नखांशुप्राचुर्यप्रसुमरमरालालिधवळः भवत्याहा भवत्याः कामाक्षि स्फुटचरणपाटल्यकपटो नदः सोणाभिक्षो नगपतितनूजे विजयते धुनानं पङ्कौघं परमसुलभं कटककुलैः विकासव्यासङ्गं विदधपराधीनमनिशं न खेन्दुज्योत्स्नभिर्विशदरुचिकामाक्षी नितराम् असामान्यं मन्ये सरसिजमिदं ते पदयुगम् करीन्द्राया दुह्यत्यलसगतिलीलासु विमलैः पयोजैर्मात्सर्यं प्रकटयति कामं कलयते पदाम्बोजद्वन्द्वं तव तदपि कामाक्षी हृदयं मुनीनां शान्तानां कथमनि समस्मै सृहयते निरस्ता सोनिम्ना चरणकिरणां तव शिवे समिन्धाना सञ्जाुचिरचलराजन्यतनये असामार्झ्यादेनं परिभवतु मे ततः समरुचाम् सरोजा जाने मुकुलयति शोभां प्रतिदिनम्